नमः शंभवाय च मयोभवाय च नमः शंकराय च नमः मयस्कराय च नमः शिवाय च शिवतराय च ईशान सर्वविद्यानां ईश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्माणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। अघोरेभ्यो घोरेभ्यो घोरघोतरेभ्यः सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतमदनाय नमो मनोमन्नाय नमः। सद्यो जातं प्रपद्यामि सद्योजाताय वै नमो नमः। भवे भवे नाति भवे भवं मामं भवो भवाय नमः। नमः सायं नमः प्रातः नमो रात्रया नमो दिवा भवाय च करवाय चोभाभ्यामकरं नमः। यस्य निश्वसितं वेदायो वेदेभ्यो लिखं जगतं निर्ममे तमां वन्दे विद्यातीर्थं महेश्वरम्। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मोक्षयमामृतात्। सर्वो वै रुद्रस्तमय रुद्राय नमोऽस्तु पुरुषो वै रुद्रः तन्मो नमो नमः। विश्वं भुवं चित्रं बहुधा जातं जायमानं च यतः सर्वो योऽस रुद्रस्तमय रुद्राय नमोऽस्तु। ॐ श्री सांब सदाशिवाय नमः।